तस्मै श्री गुरवे नमः। गतपाठे अस्माभिः तमः दशमं द्रव्यम् इति प्राभाकराणां पूर्वपक्षः अथवा मीमांसकानां पूर्वपक्षः तत्र निरूपितः। इदानीं तस्य खण्डनं भविष्यति। तमः दशमं द्रव्यं न भवति, द्रव्यमेव न भवति। तर्हि किं तमः नाम किम् अस्ति इति चेत् अत्र उच्यते। आदौ पङ्क्तिः पठ्यते, अनन्तरम् अर्थः प्रतिपाद्यते। न तमसः तेजोभावरूपत्वेनैव उपपत्तौ अतिरिक्ततत्कल्पनायां मानाभावात् न च विनिगमनाविरहात् तेज एव तमोभावस्वरूपमस्तु इति वाच्यम्। तेजसः अभावरूपत्वे सर्वानुभूत उष्णस्पर्श आश्रय द्रव्यांतरकल्पने गौरवात् तस्मात् उष्णस्पर्श गुणाश्रयतया तेजसः द्रव्यत्वं सिद्धं। तमसि नीलत्वादिप्रतीतिस्तु भ्रान्तिरेव। एवं कर्मवत्ता प्रतीतिरपि दीप अपसरणक्रियायाः एव तत्र भाणात्। तमः दशमं द्रव्यं क्लुप्तद्रव्य अनन्तर्भूतत्वे सति द्रव्यत्वात् यन्नैवं तन्नैवं यथा द्रव्यम् इति परिशेषानुमानम् उक्तम्। तत्र इदानीं मीमांसकोक्त अनुमाने स्वरूपासिद्धिः संख्यते। का नाम स्वरूपासिद्धिः इत्युक्तौ हेत्वाभासः। स्वरूपासिद्धिर्नाम कश्चन हेत्वाभासः। प्रकृते स्वरूपासिद्धेः लक्षणं किम् इति चेत् पक्षे हेत्वभावः स्वरूपासिद्धिः अथवा हेत्वभावत् पक्षः स्वरूपासिद्धिः। प्रकृते मीमांसक उक्तम् अनुमानं किं? तमः दशमं द्रव्यं क्लुप्तद्रव्य अनन्तर्भूतत्वे सति द्रव्यत्वात् इति उक्तम्। तत्र द्रव्यत्वं हेतुः, सः हेतुः प्रकृतपक्षे तमसि नास्ति इति नैयायिकैः प्रतिपाद्यते। नैयायिकैः मीमांसक उक्त अनुमानं यदस्ति तत् स्वरूपासिद्धम् इति अत्र प्रतिपाद्यते। कथमिति पश्यामः। कथं भोः अस्माभिः तमसः द्रव्यत्वम् उपपादितं खलु? नीलरूपवत्वात् क्रियावत्वात् तमः द्रव्यमिति साधितं खलु पूर्वं चेत् सत्यं, परन्तु तत्र तमसि द्रव्यत्वं न भवति। कुतः? तमः नाम किम् इत्युक्तौ तेजोभावरूपं। तमः तेजोभावरूपं, द्रव्यं न। तमः तेजोभावरूपम् इति स्वीक्रियते। तमसः तेजोभावरूपत्वस्वीकारेणैव सर्वम् उपपन्नं चेत् किमर्थं तमसः द्रव्यत्वं कल्पनीयम्? अतः तमः नाम अभावपदार्थविशेषः, अभावः। तमः नाम तेजोभावरूपं। तमः नाम तेजोभावरूपं। तथा च तमसः तेजोभावरूपत्वस्वीकारेणैव सर्वम् उपपन्नं चेत् किमर्थं तमसः द्रव्यत्वं कल्पनीयम्? पुनश्च तमसः द्रव्यत्वं यदि कल्प्यते तत् नित्यं द्रव्यं वा अनित्यं द्रव्यं वा
इति विचारः आगच्छति। तमसः नित्यद्रव्यत्वे प्रमाणमपि न भवति, यतः उत्पद्यते नश्यति इति प्रतीतेः सत्त्वात् इति वक्तव्यं। तर्हि तमसः अनित्यद्रव्यत्वे तस्य उत्पत्तिः नाशः तत्प्राग्भावः पुनः प्राग्भावध्वंसः ध्वंसप्राग्भावः इति अनेककल्पना कर्तव्या भवति। तदपेक्षया तमसः तेजोभावरूपत्वस्वीकारः एव उचितः इति लाघवप्रमाणेन तमसः तेजोभावरूपत्वं सिद्ध्यति इति अत्र उच्यते। तथा च तमः द्रव्यं न भवति परन्तु अभावरूपम् इति अत्र नैयायिकसिद्धान्तः। तदुपरि तैः आशङ्क्यते किमर्थं तमः तेजोभावरूपम् इति उच्यते, तेजः तमोभावरूपम् इति उच्यताम्। तेजसः तमोभावरूपत्वं स्वीक्रियताम्। अर्थात् यथा वा तेजः किञ्चित् द्रव्यम् इति स्वीक्रियते, पश्चात् तादृश तेजोभावः एव तमः इति भवद्भिः व्याख्यानं क्रियते नैयायिकैः। तथा मास्तु, तमः इति द्रव्यं स्वीक्रियतां, तमोभावस्वरूपमेव तेजः इति स्वीक्रियताम्। तत्र किं विनिगमकमस्ति इति प्रश्नः। अर्थात् कुत्र विनिगमकं पृच्छति इत्युक्तौ तमसः तेजोभावरूपत्वमेव स्वीकर्तव्यम् इत्यत्र विनिगमकं किमस्ति, एवमपि स्वीक्रियतां। किमिति, तमः द्रव्यं, तादृशतमोभावः एव तेजः इति स्वीक्रियताम् इति पृच्छति। तत्र नैयायिकैः विनिगमकं प्रदर्श्यते। किमिति, तेजः द्रव्यम् इति आदौ अवश्यम् अङ्गीकर्तव्यम्। यदि भवद्भिः तेजः तमोभावरूपम् इति स्वीक्रियेत, यदि तेजः तमोभावरूपम् इति भवद्भिः स्वीक्रियेत, तर्हि अयमुष्णः इति सर्वानुभवः वर्तते। सर्वेषामपि उष्णस्पर्शविषयकः अनुभवः अस्ति। अयमुष्णः इति तादृशप्रतीतिविषयः उष्णस्पर्शः यः अस्ति सः गुणः। तदाश्रयत्वेन किञ्चित् द्रव्यं कल्पनीयं स्यात् भवद्भिः। यतः तेजो नाम इदानीम् अभावरूपम् इत्युक्तं भवद्भिरेव, तमोभावरूपम् इत्युक्तं। तमोभावरूपे तेजसि कथं गुणः भवितुमर्हति? गुणाश्रयः द्रव्यमेव, न तु अभावः। तथा च तदर्थं किं कर्तव्यं भवद्भिः? अयमुष्णः इति सर्वानुभवविषयः यः अस्ति उष्णस्पर्शः, तस्य गुणत्वात् तदाश्रयीभूतं किञ्चित् द्रव्यान्तरं कल्पनीयमिति गौरवम् आपतति। अतः किं क्रियते? तेजः उष्णस्पर्शाश्रयीभूतं द्रव्यम् इति आदौ अस्माभिः व्यवस्थाप्यते। इत्युक्तौ उष्णस्पर्शः क्वचिदाश्रितः उष्णस्पर्शत्वात् यथा रूपम् इति अनुमानेन उष्णस्पर्शस्य किञ्चित् द्रव्याश्रितत्वं सिद्ध्यति इति आदौ वक्तव्यं। तत् द्रव्यं किम् इत्युक्तौ तेजः। तादृशतेजसः अभावरूपमेव तमः इति अस्माभिः अत्र प्रतिपाद्यते। तदुपरि तेषां प्रश्नः वर्तते मीमांसकानाम्। अस्माभिः पूर्वं नीलं तमश्चलति इति अबाधितप्रतीतिः, अबाधितं प्रत्यक्षं दर्शितं प्रमाणमिति। इत्युक्तौ नीलरूपवत्वेन क्रियाश्रयत्वेन च तमः प्रतीयते इत्यत्र अनुभवः दर्शितः। नीलं तमश्चलति इति अनुभवः दर्शितः। तादृश अनुभवस्य का गतिः इति तेषां प्रश्नः तत्र समाधीयते। सः अनुभवः भ्रमात्मकः अनुभवः। नीलं तमः
इति प्रतीतिः या अस्ति सा भ्रमरूपा। किमर्थम्? इदानीं तमः नाम तेजोभावरूपम् इति जातं। तथा च तेजोभावस्य तेजसः अभावरूपं यत् तमः तत्र तावत् नीलरूपादिकं भवितुं नार्हति। कुतः? अभावः इत्युक्तौ सः अद्रव्यात्मकः। अद्रव्ये रूपं तु न वर्तते। तथा च अद्रव्ये तेजोभावे तमसि रूपं न वर्तते। तथा च रूपाभाववती तादृश तेजोभावे रूपप्रकारकं यज्ञानं नीलं तमः इत्याकारकं यज्ञानं सः भ्रमात्मकः भवति। तथा च नीलं तमश्चलति इति प्रतीतिः या वर्तते सा तावत् भ्रमरूपा इति अत्र प्रतिपाद्यते। अस्तु, भवद्भिः नीलं तमः इत्यत्र रूपवत्तेन तमप्रतीतिः या अस्ति सा तावत् भ्रमरूपा इति उपपादितं। परन्तु क्रियाश्रयत्वेनापि तमप्रतीतिरस्ति खलु। नीलं तमः चलति इति अस्ति। तर्हि क्रियावत्वेन तमः प्रतीयते खलु। तर्हि क्रियावत्वात् तमसः द्रव्यत्वमेव खलु सिद्ध्येत् इति पुनः प्रश्नः। तत्र या क्रिया वर्तते, का क्रिया? नीलं तमश्चलति इति प्रतीतिविषयीभूता या क्रिया अस्ति सा तावत् तमसः न, परन्तु तेजसः अपसरणक्रिया तत्र प्रतीयते अस्माकं। दीपस्य अपसरणक्रिया एव तत्र प्रतीयते। इदानीम् अन्धकारे वयं दीपं स्वीकृत्य इतस्ततः गच्छामश्चेत् तदा तमः चलति इति अस्माकं प्रतीतिर्भवति। वस्तुतः तमः न चलति, दीप एव इतस्ततः चलति। तद्वदेव अत्रापि नीलं तमश्चलति इति प्रतीतिः या वर्तते तादृशप्रतीतिविषयीभूता या क्रिया सा तमसः न, परन्तु दीपस्य तेजसः एव सा क्रिया भवति, तमसः न। तथा च तदंशेऽपि भ्रमत्वमेव। इत्युक्तौ क्रियाभाववती तमसि क्रियाप्रकारकं यज्ञानम् एतत् नीलं तमश्चलति इति यज्ञानमस्ति सोऽपि किं भ्रमः एव, सापि प्रतीतिः भ्रमात्मिका एव इति उच्यते। अत्र एकवारं पङ्क्तिः पठ्यते। तमसः तेजोभावरूपत्वेनैव उपपत्तौ अतिरिक्तद्रव्यत्वकल्पनायां मानाभावात् न च विनिगमनाविरहात् तेज एव तमोभावरूपम् अस्तु इति वाच्यम्। तेजसः अभावरूपत्वे सर्वानुभूत उष्णस्पर्श आश्रय द्रव्यांतरकल्पने गौरवम्। तस्मात् उष्णस्पर्श गुण आश्रयतया तेजसः द्रव्यत्वं सिद्धम्। तमसि नीलत्वादि प्रतीतिस्तु इत्युक्तौ नीलरूपवत्ता प्रतीतिस्तु भ्रान्तिरेव। एवं कर्मवत्ता प्रतीतिरपि भ्रान्तिरेव। तत्र कर्मवत्ता तमसि न प्रतीयते। तर्हि का क्रिया तत्र प्रतीयते? कस्य क्रिया तत्र प्रतीयते? तमसः क्रिया तु न प्रतीयते इति उक्तं। कस्य क्रिया प्रतीयते इत्युक्तौ दीपस्य अपसरणक्रिया या वर्तते, दीपापसरणक्रिया या वर्तते सा एव नीलं तमश्चलति इति प्रतीतौ विषयीभूता क्रिया, न तु तेजोभावरूप तमसी विद्यमाना क्रिया तत्र न प्रतीयते। यतः तमसी क्रियायाः अनङ्गीकारात् अभावात्
तथा च कर्मवत्ता प्रतीतिरपि इत्युक्तौ क्रियाभाववती तमसि क्रियाप्रकारकं यज्ञानं नीलं तमश्चलति इत्याकारकं ज्ञानं भ्रमः एव इति। तस्मात् तमः न द्रव्यं नापि अतिरिक्तं द्रव्यं न द्रव्यम् अपि च क्लुप्ते पदार्थे अभावात्मके एव अंतर्भवति तमः तेजोभावरूपं तमः इति अत्र व्यवस्थापितं। तथा च तमसः द्रव्यत्व निराकरणप्रकरणम् इदानीं समाप्तम्। अत्र एकं लघु शोधनं क्रियते। तत्र तेजसः उष्णस्पर्श आश्रयत्वेन द्रव्यत्वं सिद्धं। तत्र एकम् अनुमानं पूर्वम् उक्तमासीत्। उष्णस्पर्शः क्वचिदाश्रितः उष्णस्पर्शत्वात् यथारूपमिति पूर्वम् उक्तमासीत्। तत्र किञ्चित् शोधनीयमस्ति। उष्णस्पर्शः क्वचिदाश्रितः गुणत्वात् यथारूपं दृष्टान्ते रूपे गुणत्वमस्ति, क्वचित् द्रव्य घटाद्याश्रितत्वं विद्यते। एवमेव प्रकृतपक्षे उष्णस्पर्शे गुणत्वं वर्तते, अतः तत्र क्वचित् द्रव्य आश्रितत्वं सिद्ध्यति। तच्च द्रव्यं तेजः इति पदेन अभिधीयते। तथा च उष्णस्पर्श आश्रयत्वेन तेजः इति द्रव्यं सिद्धम्। तथा च तादृशसिद्धस्य द्रव्यस्य तेजसः अभावः एव अत्र तमः इति उच्यते। एतावता द्रव्याणि नवैव इति सिद्धम्। पृथिव्यप्तेजो वायु आकाश कालदिगात्ममनांसि नवैव इति नव एव द्रव्याणि सिद्धानि इति एतावता विषयः समाप्तः। इतः परं गुणाः कति इति विचारः। रूप रस गंध स्पर्श संख्या परिमाण पृथक्त्व संयोग विभाग परत्व अपरत्व गुरुत्व द्रवत्व स्नेह शब्द बुद्धि सुख दुःख इच्छा द्वेष प्रयत्न धर्म अधर्म संस्काराः 24 गुणाः इति आहत्य 24 गुणाः सन्ति। अत्र किमपि न्यायबोधिनी व्याख्यानं किमपि नास्ति अत्र। तथापि एकवारं गुणस्वरूपं किम् इति दीपिकायाम् उक्तं, तद् आपाततः अत्र उच्यते। गुणः नाम कः? गुणस्य लक्षणं किम्? लक्षणं नाम स्वरूपं, गुणस्य स्वरूपं किम् अथवा गुणस्य असाधारणधर्मः कः? गुणो नाम कथम् अयं गुणः इति अवगन्तुं शक्यते, तत्र नियामकधर्मः कः? एदेव लक्षणम् इति उच्यते। तत्र दीपिकायाम् उक्तं द्रव्यकर्म भिन्नत्वे सति सामान्यवान् यः सः गुणः इति उक्तम्। अत्र सामान्यं नाम जातिः इत्यर्थः। सामान्यं नाम समानः धर्मः, जातिः इति अर्थः। सा जातिः उक्तेषु पदार्थेषु मध्ये त्रिषु पदार्थेषु एव अस्माभिः सा जातिः स्वीक्रियते। द्रव्ये गुणे कर्मणि च। तत्रैव जातिः इति कश्चन पदार्थः, सामान्यम् इति पदार्थः द्रव्ये गुणे कर्मणि च स्वीक्रियते। तर्हि सामान्यवन्तः पदार्थाः
के इत्युक्तौ द्रव्यगुणकर्माण्येव त्रयः पदार्थाः सामान्यवन्तः पदार्थाः इति आदौ ज्ञातव्यं। तर्हि गुणस्य लक्षणं गुणस्य स्वरूपं किं? यः सामान्यवान् भवति अपि च द्रव्यभिन्नः कर्मभिन्नश्च यः वर्तते स एव गुणः इति उच्यते अत्र। तथा च द्रव्यकर्मभिन्नत्वे सति यत् द्रव्यं न भवति, यत् कर्म न भवति, अपि तु सामान्यवान् पदार्थः, तादृशपदार्थः कः? गुणः इति उच्यते। तथा च द्रव्यकर्मभिन्नत्वे सति सामान्यवत्वं गुणस्य लक्षणम् इति अत्र दीपिकायाम् उक्तम्। ते च गुणाः 24 गुणाः सन्ति। पुनः एकवारं पठ्यते। रूपरसगन्धस्पर्शसङ्ख्यापरिमाणपृथक्त्वसंयोगविभाग परत्व अपरत्व गुरुत्व द्रवत्व स्नेह शब्द बुद्धि सुख दुःख इच्छाद्वेष प्रयत्न धर्म अधर्म संस्कार 24 गुणाः इति गुणाः 24 गुणाः सन्ति इति अत्र तर्कसङ्ग्रहे उक्तम्। इतः परं द्रव्याणि 9 सन्ति, गुणाः 24 वर्तन्ते। कर्माणि कानि? कर्माणि कति सन्ति इति चेत् तत्र उच्यते उत्क्षेपण अपक्षेपण आकुञ्चन प्रसारण गमनानि 5 कर्माणि। अर्थात् उत्क्षेपणम् अपक्षेपणम् आकुञ्चनं प्रसारणं गमनम् इति एतानि 5 कर्माणि सन्ति। तत्र इदानीं कर्मणः किं लक्षणम् इति शङ्का वर्तते। कर्मणः किं लक्षणम् इति प्रश्नस्तु वर्तते। तत्र उच्यते दीपिकायाम्, अत्रापि न्यायबोधिनी व्याख्यानं नास्ति, दीपिकातः लक्षणस्वरूपमात्रम् अत्र उच्यते। संयोगभिन्नत्वे सति संयोग असमवायिकारणत्वं कर्मणः लक्षणम्। संयोगं प्रति यत् असमवायिकारणम् अथ च संयोगभिन्नं यद् भवति तत् कर्म इति उच्यते। इदानीं असमवायिकारणत्वस्वरूपम् अग्रे निरूप्यते। इदानीं एतावत् वयं पश्यामः, संयोगं प्रति असमवायिकारणं क्रिया भवति, एवमेव संयोगोऽपि भवति। तथा च संयोग असमवायिका इदानीं कर्मणः लक्षणमुच्यते। तर्हि यथा कर्मणि मात्रं तल्लक्षणं स्यात् तथा किञ्चित् लक्षणं वक्तव्यं। तर्हि इदानीं संयोग असमवायिकारणत्वं कर्मणः लक्षणम् इति उच्यते चेत् संयोग असमवायिकारणत्वं संयोगेऽपि अस्ति इति तत्र संयोगे अतिव्याप्तिः तद्वारणाय संयोगभिन्नत्वम् इति दलम् अत्र दत्तं। तथा च संयोगभिन्नत्वे सति संयोग असमवायिकारणत्वं कर्मणः लक्षणम् इति जातम्। इदानीं संयोगभिन्नत्वमेव कर्मणः लक्षणम् अस्तु इति प्रश्नः। संयोगभिन्नत्वं घटादावपि अस्ति इति तत्र अतिव्याप्तिः तद्वारणाय संयोग असमवायिकारणत्वं। तथा च संयोगभिन्नत्वे सति संयोग असमवायिकारणत्वं कर्मणः लक्षणम्। तानि च कर्माणि 5 सन्ति। उत्क्षेपण अपक्षेपण आकुञ्चन प्रसारण गमनानि इति 5 कर्माणि सन्ति। एतावता कर्मनिरूपणमपि जातम्। इतः परं चतुर्थपदार्थः सामान्यम् इति। तच्च सामान्यं विविधं, परसामान्यम् अपरसामान्यम् इति। तदेव अत्र तर्कसङ्ग्रहे उक्तं। परम् अपरं च
चेति द्विविधं सामान्यं सामान्यं द्विविधं तच्च सामान्यं परसामान्यम् अपरसामान्यं परसामान्यम् इत्यस्य कः अर्थः इति चेत् यत् सामान्यं नाम पूर्वमेव उक्तं जातिः सामान्यं नाम जातिः या जातिः अधिकदेशवृत्तिः भवति सा जातिः परजातिः परसामान्यम् इति उच्यते। यथा इदानीं जातित्रयं स्वीकुर्मः। लौकिक उदाहरणं किञ्चित् दीयते। पुरुषत्वं मनुष्यत्वं प्राणित्वम् अत्र पश्यन्तु। पुरुषत्वं कुत्र अस्ति? पुरुषत्वरूपजातिः कुत्र अस्ति? पुरुषे एव वर्तते। परन्तु मनुष्यत्वं जातिः कुत्र अस्ति? पुरुषेपि अस्ति। अनन्तरं पुरुषभिन्नेषु नारीषु अपि वर्तते मनुष्यत्वजातिः। प्राणित्वजातिः कुत्र अस्ति इत्युक्तौ अत्र पुरुषत्ववती पुरुषेपि अस्ति, मनुष्यत्ववती मनुष्येपि अस्ति, एवमेव मनुष्यभिन्ने प्राणिषु इत्युक्तौ मार्जारः, शुनकः, कीटः तत्रापि वर्तते प्राणित्वम् इति जातिः। तथा च प्राणित्वजातिः या अस्ति सा तावत् अधिकदेशवृत्तिजातिः इति उच्यते। तथैव अत्रापि घटत्वं पृथिवीत्वं द्रव्यत्वम्। अत्र द्रव्यत्वजातिः या अस्ति सा पराजातिः इति उच्यते। घटत्वापेक्षया अधिकदेशवृत्तिजातिः पृथिवीत्वजातिः, पृथिवीत्वापेक्षया अधिकदेशवृत्तिजातिः द्रव्यत्वजातिः, द्रव्यत्वापेक्षया अधिकदेशवृत्तिजातिः सत्ताजातिः। तत्र सत्ता इति जातिविशेषः द्रव्ये गुणे कर्मणि च स्वीक्रियते। सा जातिः सर्वजात्यपेक्षया अधिकदेशवृत्तिजातिः इति उच्यते। सत्ताजातिः सर्वजात्यपेक्षया पराजातिः इति उच्यते। तथा च इदानीं किं जातं? घटत्वं पृथिवीत्वं द्रव्यत्वं सत्ता। एतासु जातिषु मध्ये सर्वापेक्षया पराजातिः का इत्युक्तौ सत्ताजातिः। एवमेव अपरजातिः इत्युक्तौ न्यूनदेशवृत्तिजातिः अपरजातिः इति उच्यते। इदानीं सत्ताजात्यपेक्षया न्यूनदेशवृत्तिजातिः का? द्रव्यत्वजातिः। द्रव्यत्वजात्यपेक्षया न्यूनदेशवृत्तिजातिः का? पृथिवीत्वजातिः। पृथिवीत्वजात्यपेक्षया न्यूनदेशवृत्तिजातिः का? घटत्वजातिः। किमर्थं? सत्ताजातिः द्रव्ये गुणे कर्मणि च अस्ति। द्रव्यत्वं कुत्र अस्ति? द्रव्ये एव अस्ति। एवमेव द्रव्यत्वं नवसु द्रव्येषु वर्तते। पृथिवीत्वं कुत्र अस्ति? पृथिव्यामेव वर्तते। पृथिवीत्वं कुत्र अस्ति? सर्वासु पृथिवीषु वर्तते। घटत्वं कुत्र अस्ति? घटे एव अस्ति। तथा च अपरसामान्यं नाम न्यूनदेशवृत्तिसामान्यम् अपरसामान्यम्, अधिकदेशवृत्तिसामान्यं परसामान्यम् इति उच्यते। तथा च सामान्यं द्विविधं परम् अपरं चेति द्विविधं सामान्यम् इति। अनन्तरं विशेषः। नित्यद्रव्यवृत्तयः विशेषाः अनन्ताः एव। विशेषः इति कश्चन पदार्थः स्वीकृतः। सः विशेषपदार्थः नित्यद्रव्येषु एव वर्तते। नित्यद्रव्याणि कानि इति चेत् तत्र पृथिव्यादिचतुष्टयपरमाणवः इत्युक्तौ पृथिवीपरमाणुः, जलपरमाणुः, तेजःपरमाणुः, वायुपरमाणुः। एतद् पृथिव्यादिचतुष्टयपरमाणवः नित्यद्रव्याणि।
एवमेव आकाशादिपञ्चकम् आकाश काल दिक् आत्म मनांसि एतानि नित्यद्रव्याणि इति उच्यते। तेषु एव वर्तते अयं विशेषपदार्थः। अतः नित्यद्रव्यवृत्तयः विशेषाः। ते विशेषाः कति इति चेत् अनन्ताः। ते विशेषाः कति अनन्ताः असङ्ख्याकाः इति अर्थः। एतावन्तः एव विशेषाः इति वक्तुं न शक्यते। अनेके सन्ति विशेषाः। अत एव उक्तं नित्यद्रव्यवृत्तयः विशेषाः अनन्ताः एव इति। अनन्तरं समवायस्तु एक एव। समवायस्तु एक एव। समवायस्तु एक एव। समवायस्तु एक एव। समवायः इति कश्चन पदार्थविशेषः। सः समवायः कति इत्युक्ते एक एव। इतः परम् एतावन्तः ये षट्पदार्थाः ते भावपदार्थाः इत्यपि उच्यते। द्रव्यगुणकर्मसामान्यविशेषसमवायाः ये सन्ति ते तावत् भावपदार्थाः। भावभिन्नः वर्तते अभावः। सः अन्तिमः पदार्थः, सप्तमः पदार्थः। सः अभावः कतिविधः इति चेत् चतुर्विधः। प्रागभावः, प्रध्वंसाभावः, अत्यन्ताभावः, अन्योन्याभावश्च इति चत्वारः अभावाः सन्ति। एकैकस्य अभावस्य लक्षणं परिचयः सर्वोपि विषयः अग्रे तर्कसङ्ग्रहे एव आगच्छति। तदानीं वयं पश्यामः। इदानीम् एतावत् अस्माभिः ज्ञातव्यम्। अभावः कति चत्वारः। प्रागभावः, प्रध्वंसाभावः, अत्यन्ताभावः, अन्योन्याभावश्च इति आहत्य चत्वारः अभावाः सन्ति। एतावता सप्तानामपि पदार्थानां लघुपरिचयः समाप्तः। इतः परं विशिष्य एकैकं द्रव्यम्, एकैकं गुणम्, एकैककर्म स्वीकृत्य तत्र विचारः प्रवर्तते। पश्यामः क्रमेण। अत्र स्थापयामः। ॐ गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः।